भृत्यशेषलेखशेखर रसूलधूलितोरणी विदूसराङ्घ्रिपीठभुजङ्गराजमालया निबद्धजाटजूटक श्रियै चिराय जायतां चकोरबन्धुशेखर। ललाटचत्वरज्वलद्धनञ्जय स्फुलिङ्गभामिपीतपञ्चसायकं नमन्निलिम्बनायकं सुधामयूखलेखया विराजमान शेखरं महाकपालि सम्पदे शिरोजटालमस्तु। करालभालवट्टिकादगद्धगद्धगज्ज्वल धनञ्जयाहुतीकृत प्रचण्ड पञ्चसायके धराधरेन्द्र नन्दिनी कुचाग्रचित्रपत्रकार कल्पनैक शिल्पिनी त्रिलोचने रतिर्मम नवीन मेघमण्डली निरुद्ध दुर्धर स्फुरद्गुहूनिशीतिनी तम प्रबन्ध बद्ध कन्दर निलिम्ब निर्झरीधरस्त।